ಶ್ರೀ ಅನ್ನಪೂರ್ಣ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ॐ श्री अन्नपूर्णायै नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ सर्वाण्यै नमः ॐ शिववल्लभायै नमः ॐ वेदवेद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्याधात्र्यै नमः शारधा नम ओम कुमार नम ओं त्रिपुराय नम ओं बालाय नम ओम लक्ष्यय नम ओं श्रिय नम ओं वयहारीण्य नम ओं भवाई नम ओं विष्णुजन्य ओम ब्रह्मादिजन्य नम ओं गणेश जन नम ओं शक् नम ओं कुमारजन्य नम ओं शुभा नम ओं प्रदाय नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन्यै नमः ॐ भवरोगहरायै नमः ॐ भव्यायै नमः ॐ सुभ्रायै नमः ॐ परमममङ्गलाय नमः ॐ भवान्यै नमः ॐ चञ्चलायै नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकलाधराय नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमात्रे नमः ॐ विश्ववन्द्यायै नमः ॐ विलासिन्य नमः ॐ आर्यायै नमः ॐ कल्याणनिलयायै नमः ॐ रुद्रान्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदाय नमः ॐ सुभावत्तायै नमः ॐ वृत्तपीनपयोधरायै नमः ॐ अम्बायै नमः ॐ संसारमधन्यै नमः ॐ मृढान्यै नमः ॐ सर्वमङ्गलाय नमः ॐ विष्णुसंसेवितायै नमः ॐ सिद्धायै नमः ॐ ब्रह्मण्यै नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ सान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्यै नमः ॐ परायै नमः ॐ आनन्दप्रदायिन्यै नमः ॐ परोपकारनिरताय नमः ॐ परमाय नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्राभवदनायै नमः ॐ पूर्णचन्द्रनिभांशुकायै नमः ॐ सुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणान्नवाय नमः ॐ शुभसौभाग्यनिलयायै नमः ॐ सुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमधन्यै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयनाय नमः ॐ साध्व्यै नमः ॐ चन्द्राग्निनयनाय नमः ॐ सत्यै नमः ॐ पुण्डरीकहराय नमः ॐ पूर्णाय नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ मायातीतायै नमः ॐ श्रेष्ठमयायै नमः ॐ श्रेष्ठधर्मायै नमः ॐ आत्मवन्दितायै नमः ॐ असृष्ट्यै नमः ॐ सङ्गरहिताय नमः ॐ सृष्टिहेतवे नमः ॐ कपर्दिन्यै नमः ॐ वृषारूढायै नमः ॐ शूलहस्ताय नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मिताय नमः ॐ स्कन्दमात्रे नमः ॐ शुद्धचित्तायै नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ धक्षायै नमः ॐ दक्षाध्वरविनाशिन्यै नमः ॐ सर्वार्धदात्र्ये नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणायै नमः इति श्रीअन्नपूर्णाष्टोत्तरशतनामावली समाप्ता